नवोत्तरशततमः सर्गः। रावणध्वजोन्मथनम्। ततः प्रवृत्तं सुक्रूरं रामरावणयोस्तदा सुमहद्वैरथं युद्धं सर्वलोकभयावहं। ततो राक्षससैन्यञ्च हरीणाञ्च महद्बलं प्रगृहीतप्रहरणं निश्चेष्टं समतिष्ठता सम्प्रयुद्धौ। ततो दृष्ट्वा बलवन्नरराक्षसौ व्याक्षिप्तहृदयाः सर्वे परं विस्मयमागताः। नानाप्रहरणैर्व्यग्रैर्भोजैर्विस्मितबुद्धयः तस्थुः प्रेक्ष्य च सङ्ग्रामं नाभिजग्नुः परस्परं। रक्षसां रावणञ्चापि वानराणां च राघवं पश्यतां विस्मिताक्षाणां सैन्यं चित्तमिव बभौ। तौ तु तत्र निमित्तानि दृष्ट्वा रावणराघवौ कृतबुद्धिस्थिरामर्षौ युयुधातेऽख्यभीतवत्। जीतव्यमिति काकुत्स्थो मर्तव्यमिति रावणः धृतौ स्ववीर्यसर्वस्वं युद्धे दर्शयतां ततः क्रोधाद्दशग्रीवः शरान् सन्धाय वीर्यवान् मुमोच ध्वजमुद्दिश्य राघवस्य रथे स्थितं। ते शरास्तमानासाद्य पुरन्धररथध्वजं रथशक्तिं परामर्श्य निपेतुर्धरणीतले। ततो रामोऽभिसङ्क्रुद्धश्चापमायम्य वीर्यवान् कृतप्रतिगतं कर्तुं मनसा सम्प्रचक्रमे। रावणध्वजमुद्दिश्य मुमोच निशितं शरं महासर्पमिवासह्यं ज्वलन्तस्वेन तेजसा जगाम च महीं छित्त्वा दशग्रीवध्वजं शरः स निकृत्तोपतद्भूमौ रावणस्य रथध्वजः। ध्वजस्योन्मथनं दृष्ट्वा रावणः सुमहाबलः सम्प्रदीप्तो भवत्क्रोधादमर्षात् प्रदहन्निव। स रोषवशमापन्नः शरवर्षं महद्वमन् रामस्य तुरगान् दीप्तैः शरैर्विव्याध रावणः। ते विद्धा हरयस्तत्र नास्खलन्नापि बभ्रमुः बभूवुः स्वस्थहृदयाः पद्मनालैरिवा हताः। तेषामस्सम्भ्रमं दृष्ट्वा वाजिनां रावणस्तदा भूय एव सुसंक्रुद्धः शरवर्षं मुमोचः। गदाश्च परिघाशैव चक्राणि मुसलानि च गिरिशृङ्गाणि वृक्षांश्च तथा शूलपरश्वथान् मायाविहितमेतत्तो शस्त्रवर्षमपातयत्। तुमुलं त्रासजननं भीमं भीमप्रतिस्वनं तद्वर्षमवभद्युद्धे नैकशस्त्रमयं महत्। विमुष्य राघवरथं समन्ताद्वानरे बले सायकैरन्तरिक्षं च चकाराशो निरन्तरं सहस्रशस्ततो बाणानाशन्ता हृदयोद्यमः मुमोच च दशग्रीवो निस्सङ्गेनान्तरात्मना। व्यायच्छमानं तं दृष्ट्वा तत्परं रावणं रणे प्रहसन्निव काकुत्स्थः सन्धथे सायकांश्रितान् स मुमोच ततो बाणान् रणे शतसहस्रशः। तान् दृष्ट्वा रावणश्चक्रे स्वशरैः खन्निरन्तरं ततस्ताभ्यां प्रमुक्तेन शरवर्षेण भास्वता शरबद्धमिव भाति द्वितीयं भास्वदम्बरं नानिमित्तो भवद्बाणो नातिभेत्तान् निष्फलः। अन्योन्यमभिसंहत्य निपेतुर्धरणीतले तथा विसृजतोर्बाणान् रामरावणयोर्मध्ये प्रायुध्यतामविच्छिन्नमसन्त्यौ सव्यदक्षिणं चक्रुतुश्च शरौघैस्तौ निरुच्छ्वास विवाम्बरं। रावणस्य हयान् रामो हयान् रामस्य रावणः जग्नुतुस्थौ तथान्योन्यं कृतानुकृतकारिणौ। एवं तु तौ सुसंक्रुद्धौ चातुर्युद्धमद्भुतं मुहूर्तमभवद्युद्धं तुमुलं रोमहर्षणं। प्रयुध्यमानौ समरे महाबलौ श्रितैः शरैर्रावणलक्ष्मणाग्रजौ ध्वजावपातेन स राक्षसाधिपो भृशं प्रचुक्रोध तथा रघुत्तमे। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे रावणध्वजोन्मथनं नाम नवोत्तरशततमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।